सीतारामस्तोत्रम् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्क्रियां रघूनां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगाम् कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्दनार्धभुजामध्यं कुङ्कुमार्धकुचस्थलीं चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकाम् शरणागतगोप्तारं प्रणिपातप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभाम् दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणाम् अनुक्षणं कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यद्य कृतार्थताम् अनेन स्तौति यस्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्या सम्पत् सकलार्थदा एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् यः पठेत् प्रातरुत्थाय सर्वान् कामानुवाप्नुयात् इति हनुमत्कृत सीतारामस्तोत्रं सम्पूर्णम्।